चतुश्चत्वारिंशः सर्गः। जम्बुमालीवधः। सन्दिष्टो राक्षसेन्द्रेण रहस्तस्य सुतो बली। जम्बुमाली महादंष्ट्रो निर्जगामधनुर्धरः। रक्तमाल्याम्बरधर स्रग्विरुचिरकुण्डलः महान् विवृत्तनयन चण्डसमरदुर्जयः। धनुशक्रधनुप्रख्यं महद्रुचिरसायकम् विस्फारयानो वेगेन वज्राशनिसमस्वनं। तस्य विस्फारघोषेण धनुषो महता दिशः प्रदिशश्च नभश्चैव सहसा समयपूर्यत। हतेन खरयुक्तेन तमागतमुदीक्ष्य सः हनुमान् वेगसम्पन्नो जहर्ष चननाद च तं तोरणविटङ्कस्थं हनुमन्तं महाकपिं। जम्बुमाली महाबाहुर्विव्याधनिशितैशरैः अर्धचन्द्रेण वदने शिरस्येकेन कर्णिना बाहवोर्विव्याधनाराचैर्दशभिस्तं कपीश्वरं। तस्य तच्छुशुभे ताम्रं शरैणाभिहतं मुखं शरदीवाम्बुजं फुल्लं विद्धं भास्कररश्मिना। तत्तस्य रक्तं रक्तेन रञ्जितं शुशुभे मुखं यथा आकाशे महापद्मं सिक्तं चन्दनबिन्दुभिः। चुकोपबाणाभिहतो राक्षसस्य महाकपिः ततः पार्श्वेति विपुलां ददर्श महतीं शिलां। तरसा तां समुत्पाट्य चिक्षेप बलवद्बली तां शरैर्दशभिः क्रुद्धस्ताडयामास राक्षसः। विपन्नं कर्म तद्दृष्ट्वा हनुमांश्चण्डविक्रमः सालं विपुलमुत्पाट्य भ्रामयामास वीर्यवान्। भ्रामयन्तं कपिं दृष्ट्वा सालवृक्षं महाबलं चिक्षेप सुबहून् बाणान् जम्बुमाली महाबलः। सालं चतुर्भिश्चिच्छेद वानरं पञ्चभिर्भुजे उरसेकेन बाणेन दशभिस्तु सनान्तरे। सशरैः पूरिततनुः क्रोधेन महातावृतः तमेव परिगं गृह्य भ्रामयामास वेगतः। अतिवेगेन भ्रामयित्वा बलोत्कटः परिगं पातयामास जम्बुमालेर्महोरसि। तस्य चैव शिरो नास्ति न बाहू न च जानुनी न धनुर्न रथो नाश्वास्तत्र दृश्यन्ते शवः। स हतस्तरसा तेन जम्बुमाली महाबलः पपात निहतो भूमौ चूर्णिताङ्गविभूषणः। जम्बुमालिं च निहतं किंकरांश्च महाबलान् चुक्रोध रावणः श्रुत्वा कोपसंरक्तलोचनः। सरोषसंवर्तित ताम्रलोचन प्रहस्तपुत्रे निहते महाबले अमात्यपुत्रान् अतिवीर्यविक्रमान् समाधिदेशाशु निशाचरेश्वरः। इति श्रीमद् रामायणे सुन्दरकाण्डे 44 सर्गः।